जगत्ताय कृष्णाय गोविंदाय नमो नमः। इदं श्रीशते लक्ष्मीशापतन्यं बहोरात्रे पार्श्वेन छत्राणि रूपस्विनुव्यात्तुं कृष्णालीखाणां मीखानं सर्वलोकैमीखाणः। इदं गौरी कन्या देवेभ्यै नमो नमः। अथ धूपं पुष्पं समर्पयामि मल्लिकादीनि सुगन्धीनि मालित्यादीनि वै प्रभो मया नीतानि पुष्पाणि यथा कालो ध्रुवाणि च। इदं पुष्पं पुष्पाणि समर्पयामि श्री गौरी कन्या देवेभ्यै नमः। इदं श्रीनमो दूर्वादलानि च काण्डात् काण्डाते प्ररोहन्ति परुखं परुष्परिः एवानो दूर्वे प्रतनुं सहस्रेणानिशतेन च। हरिश्वेते त्रीणि पुत्राणि दूर्वाङ्कुरान् दूर्वादलानि श्री गौरी कन्या देवेभ्यै नमः।